Maheshwarat Kritsnam Vyakaranam Proktam Tasmai Pāṇinaye Namaha Vakyakaram Vararuchim Bhashyakaram Patanjalim Pāṇinim Sutrakarancha Pranatosmi Munitrayam Rilrik E Om Ai Auch Hayavarat Lan Yamangananam Jhavaya Ghadhadas Jabagadadas Kapa chatata chatatava kapaya shashashar hal. Paramadaraniyan Swami Charanan Pranamya Samupasthitan Vidushascha Pranamya Adya Shekhara Drishtya Laghuśabdendu Shekhara Drishtya Samarthaḥ Padavidhiḥ Iti Sutra Vishaye Kinchit Vyakhyayati Atra Samartha padam samarthasrite lakshanikam iti dikshit nagesha nageshadayah nagesha bhattastu padvidhi shabdah padvidhi sahcharita parah iti vyakhyanam jatam tatra hyah sri charanaihi aham prishtah yat यथा पदविधि शब्दस्य लक्षणायाः आवश्यकता नास्ति तदवत् कथञ्चित् समर्थ पद पदेपि यदि लक्षणा लक्षणां विना समर्थाश्रित पदस्य लाभः संभवति चेत् लक्षणा वृत्तेः स्वीकारः अनावश्यकः यतो हि भगवता पाणिनिना समर्थः पदविधि इति सूत्रमेव लिखितं तत्र व्याख्याकृद्भिः समर्थाभेदस्य पदविधि पदार्थे वादितत्वात् समर्थ शब्दः समर्थाश्रिते लाक्षणिकः इत्युक्तम् अत्र समर्थपदं लक्षणा बिना लक्षणां बिनापि समर्थाश्रित इत्यर्थस्य बोधकं भविष्यति तथा हि व्याकरण शास्त्रे एकं सूत्रं वर्तते आर्ष आदिभ्यः अच् इति सूत्रं अत्र अनेन सूत्रेण मत्वर्थीयः अच प्रत्ययः विधीयति एवञ्च समर्थः अस्यास्ति इति समर्थः समर्थ शब्दात् अर्ष आदिभ्यः अच इति सूत्रेण मत्वर्थीये अच प्रत्यये कृते समर्थ अ इति जाते भसंज्ञायाम् अकारलोपे समर्थ इति पदम् अत्र मत्वर्थे विहितस्य अच प्रत्ययस्य आश्रयः इत्यर्थः एवञ्च सूत्रे समर्थपदं समर्थत्वपरं तस्य आश्रयः इत्युक्ते समर्थाश्रयः एवञ्च पदविधिः समर्थाश्रयः इत्युक्ते समर्थाश्रितो भवति अतः समर्थपदस्य लक्षणां विनापि तथा अर्थः कर्तुं शक्यते तस्मात् भगवान पाणिनिः समर्थ पदविधि इत्येव सूत्रं उक्तवान् नतु भगवतः पाणिनेः समर्थ पदस्य समर्थाश्रिते लक्षणा अस्तु इति आग्रहः वर्तते तर्हि टीकाकृद्भिः तथा किमर्थम् उक्तं यत् टीकाकर्तॄणाम् अयम् अभिप्रायः समर्थ पदे अर्षा आद्यजन्तत्वं आश्रित्यापि तथा अर्थः कर्तुं शक्यते किञ्च समर्थपदस्य समर्थाश्रिते लक्षणां कृत्वापि तथा अर्थः कर्तुं शक्यते यथा पदविधिः समर्थाश्रितो भवति इत्युक्ते समर्थं सामर्थ्यं पदविधिः आश्रयते इत्युच्यमाने सामर्थ्यस्य आश्रयः पदविधिः भवत्येव अतः
Avidha vritya eva samarthapadam samarthasrayam vyachashte ataha samarthapadasya lakshanayaha avashakta nasti. Tasmat Samarthaḥ Padavidhiḥ sutre samartha iti padam mukhyarthabodhakam padavidhiḥ iti padam api mukhyarthabodhakam ubhaya padepi lakshana nangi karya. Atayeva bhagavata bhashyakrita natu padavidhi shabdasya lakshanakrita natu samartha padasya lakshanakrita kevalam samarthyam dvividham samartha padasya samarthyam ityartha evancha bhagavata bhashyakrita samarthyam dvividham vipyaksharupam samarthyam ekarthi bhavarupam samarthyam ityeva vyakhyatam natu padavidhihi samartho nabhavati ityupakramya samartha shabdasya samarthas श्रिते लक्षणा भवति इत्युक्तम् अतः भगवतः ऋषेः अत्र अस्मिन्नेव अर्थे तात्पर्यम् किञ्च अन्यत्रापि शेखर कृद्भिः नागेश भट्टैश्च अर्श आदिभ्यः अच् इति सूत्रेण अच् प्रत्ययं स्वीकृत्य तथा अर्थः प्रतिपाद्यते यथा द्विर्वचनेचि इति सूत्रं वर्तते द्विर्वचनेचि तत्र द्विर्वचन शब्दः वर्तते द्विर्वचन शब्दे द्विर्वचनं अस्य अस्ति इति इत्युक्ते द्वित्व निमित्तं द्विर्वचनं अस्य अस्ति इति अर्श आद्यजन्तं आश्रित्य तथा व्याख्यानं शेखर कृद्भिः अथ च भट्टोजी दीक्षितैः स्वीकृतम् तर्हि अत्रापि समर्थपदे अर्श आदिभ्यः अच् इति सूत्रेण मत्वर्थीयाच् प्रत्ययं स्वीकृत्य तथा यथा अभिष्टः अर्थः तस्य प्रतिपत्तिः भवितुमर्हति तस्मात् समर्थपदे पदस्य लक्षणा नाङ्गीकार्या अधुना समर्थपदस्य समर्थः पदविधिः इति सूत्रस्य कीदृशः अर्थः इत्याकांक्षायां शेखरकारः ब्रवीति यत् समर्थः पदविधिः इति सूत्रे विधिशब्दः कर्मसाधनः अर्थात् विधीयते इति विधिः इत्युक्ते कार्यम् पदस्य विधिः पदविधिः अत्र शेषष्ठ्या समासः षष्ठी इति सूत्रेण एवञ्च पद संबंधी विधि पद विधि शब्दस्य अर्थः समर्थ पदं समर्थाश्रिते लाक्षणिकं एवञ्च समर्थः समर्थाश्रितः पद विधि समर्थाश्रितः पद विधि इत्युक्ते यः पद संबंधी विधिः स समर्थाश्रितो भवति समर्थ पदस्य समर्थाश्रिते किमर्थं लक्षणा भवति तर्हि शेखरकारः ब्रवीति यत् सामर्थ्यं न साक्षात् पदविधिविशेषणं पदविधेः सामर्थ्यं साक्षात् विशेषणं नास्ति अपि तु आश्रयद्वारा विशेषणं वर्तते अतः किन्तु सामर्थ्यवाचकं पदं सूत्रे समर्थ इति पदम् उपात्तं तस्य साक्षात् विशेषणत्वं पदविधिपदार्थे न सम्भवति अतः समर्थपदस्य समर्थाश्रिते लक्षणां स्वीकृत्य भट्टोजी दीक्षितेन समर्थपदस्य समर्थाश्रितार्थकत्वं प्रतिपादितम् अतः विधिशब्दः कर्मसाधनः शेषष्ठ्या समासः तथा पदविधिशब्दस्य अर्थः पदसम्बन्धीति पदविधिश्च समासादिः तस्य न सामर्थ्यं साक्षात् विशेषणम् इत्युक्ते समर्थपदस्य सामर्थ्यम् इत्यर्थः तच्च सामर्थ्यं पदविधि इत्यस्य साक्षात् विशेषणं भवितुं नार्हति अपि तु आश्रयद्वारा एव विशेषणं भवितुमर्हति तस्मात् समर्थपदस्य समर्थाश्रिते लक्षणा अङ्गीकृता अग्रे अतः भट्टोजी दीक्षितः पद संबंधी यः विधि स समर्था श्रित इति अत्र अतः इति पदेन नागेश भट्टः
स्वकीयम अभिप्रायम नैव ब्रवीति अत आह इत्युक्ते दीक्षितः आह मया तु नोच्यते अतः नागेश भट्टो भी जानाति समर्थ शब्दस्य समर्थाश्रिते लक्षणां विनापि तथार्थस्य प्रतिपत्तिः भवितुमर्हति परन्तु अयम् लघु शब्देन्दुशेखरः ग्रन्थः सिद्धान्तकौमुद्याः व्याख्याभूतः वर्तते तस्मात् सिद्धान्तकौमुद्यां श्रीमता भट्टोजिदीक्षितेन यः अर्थः प्रतिपाद्यते तस्य अर्थस्य अधुना लाभः कथं भवति इति प्रतिपादयति नागेशभट्टः अतः नागेशभट्टस्य मतेऽपि समर्थपदस्य लक्षणा नाङ्गीकार्या इत्यत आह इति पदस्वारस्येन प्रतीयते अन्यथा स्वस्य कृते आह शब्दस्य प्रयोगः नैव युक्तः इत्यत आह इत्युक्ते दीक्षितः आह दीक्षितः समर्थपदस्य समर्थाश्रित इति अर्थम् आह तेन मम मते इत्युक्ते नागेश मते लक्षणां विनापि समर्थ शब्दः समर्थाश्रितार्थक परः भविष्यति इति सूचितम् अधुना सामर्थ्यञ्च भाष्योक्तमेव अर्थं नागेशभट्टः वदति भाष्ये समर्थः पदविधिति सूत्रे पदकृत्य प्रदर्शनानन्तरं सामर्थ्यं द्विविधं व्यपेक्षारूपं सामर्थ्यम् एकार्थीभावरूपसामर्थ्यञ्च इत्युपक्रम्य अत्र वृत्तिषु व्यपेक्षारूपसामर्थ्यस्य ग्रहणं कर्तव्यम् एकार्थीभावरूपसामर्थ्यस्य वा इति विकल्प्य उभयोः पक्षयोः दोषान् प्रदाय तत्र भगवता भाष्यकृता योऽसौ एकार्थीभावरूप कृतः विशेषः सोऽत्र वक्तव्यः इति वचनं निगदितम् अस्य वचनस्य यद् व्याख्यानं वर्तते प्रदीपटीकायां प्रदीपो द्योते वा तदेव व्याख्यानमत्र नागेशभट्टः प्रस्तौति इत्युक्ते कृत् तद्धित समासैक देश सनाद्यन्त धातुरूपाशु वृत्तिषु व्यपेक्षारूपं सामर्थ्यं न ग्राह्यम् अपितु एकार्थीभावरूपसामर्थ्यमेव ग्राह्यम् अतः सामर्थ्यं चात्र न व्यपेक्षा व्याख्यानात् कस्य व्याख्यानात् इत्युक्ते शिष्टकृतात् व्याख्यानात् के शिष्टाः तर्हि अस्माकं कृते भगवन्तः भाष्यकारा एव शिष्टाः अतः शिष्टकृतात् व्याख्यानात् पञ्चष्वपि वृत्तिषु व्यपेक्षारूपं सामर्थ्यं नास्ति अपितु एकार्थीभावरूपमेव सामर्थ्यं वर्तते अधुना प्रश्नः स्यात् यत् शिष्टकृतं व्याख्यानं कीदृशं वर्तते येन व्याख्यानेन अत्र एकार्थीभावरूपसामर्थ्यस्य ग्रहणं स्यात् अत्र उच्यते यत्र विकल्पः बोध्यते यत्र विकल्पः वर्तते तत्र सन्देहः भवति यथा अणप्रत्ययः वर्तते इणप्रत्ययः अयम् अणप्रत्ययः अ इ उणसूत्रघटकणकारेणापि भवितुमर्हति लणसूत्रघटकणकारेणापि भवितुमर्हति अतः यस्मिन् सूत्रे अणप्रत्ययस्य ग्रहणं वर्तते तस्मिन् सूत्रे सन्देहः भवति यत् अणप्रत्ययः पूर्वणकारनिष्पन्नो ग्राह्यः परणकारनिष्पन्नो वा यथा अणुदित्सवर्णस्य चाप्रत्ययः अणोप्रगृह्यस्यानुनासिकः इत्यादिसूत्रेषु अणप्रत्यहारबोधकशब्दस्य अण इत्यस्य ग्रहणं वर्तते तत्र अणप्रत्यहारः पूर्वोक्तरीत्या लणसूत्रघटक अणकारेणापि निष्पादयितुं शक्यते अ इ उणसूत्रघटकणकारेणापि अतः तत्र भवति अयं सन्देहः अणप्रत्यहारः पूर्वणकारेण ग्राह्यः परणकारेण वा तत्र भगवान् भाष्यकारः
ब्रवीति यत् व्याख्यानतो विशेष प्रतिपत्तिर नहि संदेहाद लक्षणम्। अर्थात शास्त्रम किं करोति, शास्त्रम शास्त्रस्य कथं प्रवृत्तिर वर्तते, प्रवृत्ते शास्त्रस्य किं कारणम्, तर्हि असंदिग्धानुष्ठान सिद्ध्यर्थम् शास्त्रम वर्तते। इत्युक्ते संदेह क्वचित् संदेहः न स्यात् एतदर्थं शास्त्रं भवति, शास्त्रं भवति असंदिग्धानुष्ठान सिद्ध्यर्थं शास्त्रं भवति। एवञ्च असंदिग्धानुष्ठान सिद्ध्यर्थे अत्र व्याकरण शास्त्रे संदिग्धोच्चारण रूपाचार्य व्यवहारेण संदेह निवृत्तेः व्याख्यानातरिक्त व्याख्यानातरिक्तोपाया भाव एव सूच्यते। तथा च यत्र संदेहः भवति तत्र संदेह निवृत्तिः व्याख्यानेन भवति, व्याख्यानतो विशेष प्रतिपत्तिः नहि संदेहाद लक्षणम्। अर्थात यत्र संदेहः तत्र व्याख्यानेन शिष्टकृत व्याख्यानेन संदेहस्य निवृत्ति कार्या, न तु तत्र संदेहात् लक्षणम् अलक्षणम् अननुष्ठापकम् लक्षा लक्ष्या साधकम् इति तु न ध्येयम्। अत्रापि द्विविधं सामर्थ्यमस्ति, विपेक्षारूपं सामर्थ्यम् एकार्थीभावरूपसामर्थ्यं च। तत्र भवतां संदेहः स्यात् यत् पञ्चश्वपि वृत्तिषु एकार्थीभावरूपं सामर्थ्यमस्ति व्यपेक्षारूपं सामर्थ्यं वा, तर्हि एतादृशसन्देहे प्राप्ते भगवतः भाष्यकारस्य व्याख्यानेन सन्देहस्य निवृत्तिः कार्या। तज् व्याख्यानं कीदृशं वर्तते तदेव अधुना व्याख्यानं प्रस्तौति। अग्रे व्याख्यानात् कत तद् व्याख्यानं कीदृशमस्ति इति चेत् समासादिषु वृत्तिषु व्यपेक्षारूपसामर्थ्यस्य ग्रहणं कर्तुं न शक्यते। कथं, यदि व्यपेक्षारूपसामर्थ्यस्य ग्रहणं स्यात् तर्हि व्यपेक्षायां सामर्थ्ये पूर्वपदस्यापि अर्थो भवति उत्तरपदस्यापि अर्थो भवति, तथा च राजपुरुष इत्यादौ राजपदं स्वातन्त्रेण स्वकीयम् अर्थम् उपस्थापयति, पुरुषपदमपि स्वातन्त्रेण स्वकीयम् अर्थम् उपस्थापयति। एवञ्च इतरविशेषणान्वयं प्रति स्वातन्त्रेण पदजन्योपस्थितिः कारणम् इति कार्यकारणभावः। इतरविशेषणान्वयं प्रति स्वातन्त्रेण पदजन्यपदार्थोपस्थितिः कारणम्। राजपुरुष इति वृत्तौ राजपदं स्वातन्त्रेण स्वकीयम् अर्थम् उपस्थापयति व्यपेक्षायां सामर्थ्ये, तत्र विशेषणान्तरस्य ऋद्धादेः अन्वयः स्यात्। एवञ्च ऋद्धस्य राजपुरुषः इति प्रयोगापत्तिः स्यात्। एतच्च अस्माभिः प्रागपि विचारितम्। अतः समासादिषु वृत्तिषु व्यपेक्षारूपसामर्थ्यस्य ग्रहणं कर्तुं न शक्यते, अपि तु एकार्थीभावरूपसामर्थ्यस्यैव ग्रहणं कार्यं। तद् उच्यते समासादिषु वृत्तिषु तस्यासंभवात् इत्युक्ते व्यपेक्षारूपसामर्थ्यस्य असंभवात् एकार्थीभावरूपसामर्थ्यमेव तत्र ग्राह्यम्। अधुना नागेशः वदति यत् एकार्थीभावरूपसामर्थ्यस्य किं लक्षणं, कोऽयं किमिदम् एकार्थीभावरूपं सामर्थ्यम् इति चेत् विशेष्यविशेषणभावावगाह्युपस्थितिजनकत्वम् एकार्थीभावत्वम्। विशेष्यविशेषणभावावगाह्युपस्थितिजनकत्वम् एकार्थीभावत्वम्। यत्र एकार्थीभावरूपं सामर्थ्यं भवति तत्र तेन सामर्थ्येन या उपस्थितिर्भवति, उपस्थितिरित्युक्ते ज्ञानं,
तस्मिन् ज्ञाने भासमानः यः विषयः स विषयः क्वचित् प्रकारतया भासते क्वचित् विशेष्यतया भासते यथा पश्यन्तु राजपुरुष राजपुरुष इत्यत्र एकार्थी भाव रूपं सामर्थ्यमस्ति तत्र राजपुरुष शब्देन राजविशिष्टः पुरुषः अयम् अर्थः बोध्यते तत्र अस्मिन् अर्थे राजपदार्थः प्रकारतया भासते पुरुषपदार्थः विशेष्यतया भासते एवञ्च राजपुरुष इति पदे विशेष्य विशेषण भावावगाह्युपस्थिति इत्युक्ते राजनिष्ठ प्रकारता निरूपित पुरुषनिष्ठ विशेष्यता साल्युपस्थिति यम उपस्थिति विशेष्य विशेषण भावावगाह्युपस्थिति वर्तते यस्याम उपस्थितौ विशेष्यम अवगाहते विशेषणम अवगाहते सा उपस्थिति विशेष्य विशेषण भावावगाह्युपस्थिति कथ्यते एवञ्च विशेष्य विशेषण भावावगाह्युपस्थिति राजनिष्ठ प्रकारता निरूपित पुरुषनिष्ठ विशेष्यता साल्युपस्थिति तादृश उपस्थिति जनकत्वं कुत्र वर्तते राजपुरुष इति वृत्तौ वर्तते अतः एतादृशोपस्थितिजनकत्वमेव एकार्थी भावत्वम् अवगतम् कथम् एकार्थी भावरूपसामर्थ्यस्य ग्रहणे भाष्यं किं प्रमाणं तर्हि भगवता नागेशभट्टेन उच्यते भगवता भाष्यकृता समर्थपदस्य संसृष्टार्थं समर्थम् इति व्युत्पत्ति कृता संसृष्टार्थं समर्थम् इति व्युत्पत्ति कृता अनया व्युत्पत्त्या विशेष्य विशेषण भावावगाह्युपस्थिति एका उपस्थिति अस्ति संश्लेषः इत्युक्ते सम्बन्धः संश्लेषः इत्युक्ते सम्बन्धः तत्र उपस्थितिः एका वर्तते एकस्याम् उपस्थितौ कश्चन पदार्थः प्रकारविधया भासते कश्चन पदार्थः विशेष्यविधया भासते एवञ्च उपस्थितिः एका वर्तते परन्तु इयम् एका उपस्थितिः विशेष्य विशेषण इत्युक्ते विशेषणसंश्लिष्ट विशेष्यावगाहि उपस्थिति वर्तते अत्र अस्याम् उपस्थितौ विशेषणस्यापि विशेषण इत्युक्ते प्रकारस्यापि संश्लेषः सम्बन्धः वर्तते अतः विशेष्य विशेषणसंश्लिष्ट विशेष्य विषयकोपस्थितिः राजनिष्ठ प्रकारता निरूपित पुरुषनिष्ठ विशेष्यता साल्युपस्थितिः तादृश उपस्थितिजनकत्वं राजपुरुष इति पदे वर्तते अतः संसृष्टं संसृष्टार्थं समर्थः इति भाष्योक्तवचनप्रामाण्येन समासादिषु वृत्तिषु एकार्थी भावरूपं सामर्थ्यं तच्च विशेष्य विशेषण भावावगाह्युपस्थिति जनकत्वरूपं गृह्यते अत एव इति ग्रन्थः अग्रे वर्तते अत एव इत्युक्ते समासादिषु वृत्तिषु एकार्थी भावरूपसामर्थ्यस्वीकारादेव समासादिषु वृत्तिषु एकार्थी भावरूपसामर्थ्यस्वीकारादेव राजपुरुष इति समासे राजपदार्थे ऋद्धपदार्थस्य विशेषणतया अन्वयो न भवति यदि व्यपेक्षारूपं सामर्थ्यं स्यात् तर्हि राजपदस्य स्वातन्त्र्येण अर्थबोधकत्वमस्ति पुरुषपदस्य स्वातन्त्र्येण अर्थबोधकत्वं वर्तते तथा च यथा ऋद्धस्य राज्ञः पुरुषः इति प्रक्रियावाक्ये राजपदस्य स्वातन्त्र्येण अर्थोपस्थापकत्वात् तत्र विशेषणान्तरस्य ऋद्धादेः अन्वयो भवति कथम् अधुना कार्यकारणभावः वर्तते विशेषणान्तरान्वयं प्रति स्वातन्त्र्येण उपस्थितिः कारणं ऋद्धस्य राज्ञः पुरुषः अत्र राजपदेन राजपदार्थस्य स्वातन्त्र्येण उपस्थितिः अस्ति
स्वातंत्रेण उपस्थिति वर्तते अतः अत्र स्वातंत्रेण उपस्थितिर अस्ति तस्मात् रिद्ध पदार्थस्य राज पदार्थे विशेषणतया अन्वयो भवति। अधुना समासादिषु वृत्तिष्वपि यदि राजपदे पदं स्वातंत्रेण स्वकीयं अर्थं उपस्थापयेत् तथा सति तत्रापि स्वातंत्रेण उपस्थितिः राजपदार्थस्य भवति अतः विशेषणान्तरस्य रिद्धादेः तत्र अन्वयः स्यात्। एवञ्च रिद्धस्य राजपुरुषः इति प्रयोगस्य आपत्ति स्यात्। अस्माकं नये इत्युक्ते एकार्थी भाव रूप सामर्थ्य स्वीकारे तु तादृशः दोषः न भवति यतो हि अत्र विशेष्य विशेषण भावावगाही एका उपस्थितिः वर्तते राजनिष्ठ प्रकारता निरूपित पुरुषनिष्ठ विशेष्यता साल्ली उपस्थितिः। एवञ्च राजनिष्ठ प्रकारता निरूपित पुरुषनिष्ठ विशेष्यता वर्तते सः एकः अर्थः तस्य एकदेशः वर्तते राजपदार्थः तत्र रिद्धपदार्थस्य अन्वयः भवितुं नार्हति पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति नियमात्। अतः एकार्थीभावरूपसामर्थ्यस्वीकारे रिद्धस्य राजपुरुषः इति प्रयोगस्य आपत्तिः नास्ति व्यपेक्षारूपसामर्थ्यस्वीकारे तु रिद्धस्य राजपुरुषः इति प्रयोगस्य आपत्तिः वर्तते तस्मात् एकार्थीभावरूपमेव सामर्थ्यम् अङ्गीकार्यम्। अधुना एकः दोषः आगतः आसीत् देवदत्तस्य गुरुकुलम् अत्र देवदत्तस्य गुरुकुलम् अत्रापि देवदत्तस्य गुरौ अन्वयः न सम्भवति तर्हि तस्य कृते प्राक् अस्माभिः विचारः कृतः आसीत् यत् द्वौ मार्गौ अस्तः एकः मार्गः नित्यसाकाङ्क्षस्थले गुरुपदा देवदत्तपदार्थस्य गुरौ अन्वयः अपरः मार्गः देवदत्तपदार्थस्य साक्षात् कुले एव अन्वयः किन्तु तत्र सम्बन्धः गुरुद्वारकः इति प्रागस्माभिः अभिहितम्। अत्र नागेशभट्टः देवदत्तस्य गुरुकुलम् इत्यत्र नित्यसाकाङ्क्षस्थले एकदेशान्वयः भवति इति प्रतिपादयति। तत्र भवतां प्रश्नः स्यात् यत् अस्तु एकदेशान्वयः अस्तु किन्तु न्यायः वर्तते पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन अयं न्यायस्तु तिष्ठत्येव अतः तदेव अधुना तदेव न्याये एतत् प्रयोगप्रामाण्येन न्याये सङ्कोचः कार्यः एतत् प्रयोगप्रामाण्येन सङ्कोचः स सङ्कोचः कीदृशः भवति इत्येव प्रतिपाद्यते। अधुना देवदत्तस्य गुरुकुलम् इत्यत्र देवदत्तपदार्थस्य गुरुकुलपदार्थैकदेशे अन्वयः भवति प्रथमकल्पे तर्हि प्रथमकल्पे पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमविरोधः अस्त्येव। तर्हि तत्र उच्यते वैयाकरणैः यद्यत्पदार्थप्रतार्थतावच्छेदकयोः अन्वयबोधः प्रामाणिकः तत्तदतिरिक्तस्थलेषु पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन अयं नियमः प्रवर्तते। यद्यद् पदार्थपदार्थतावच्छेदकयोः पदार्थतावच्छेदकः भवति पदार्थैकदेशः पदार्थैकदेशः पदार्थतावच्छेदको भवति एवञ्च यद्यद् पदार्थपदार्थतावच्छेदकयोः अन्वयबोधः प्रामाणिकः तत्तदतिरिक्तस्थले पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमः प्रवर्तते। यथा सम्पन्नो व्रीहिः सम्पन्नो व्रीहिः इति वाक्यं वैदिकवाक्यं वर्तते अत्र सम्पन्नता एकस्मिन् व्रीहौ न सम्भवति सम्पन्नता एकस्मिन् व्रीहौ न सम्भवति किन्तु अपि तु अनेकव्रीहिष्व एव सम्पन्नता सम्भवति
तस्मात् संपन्नो ब्रीहिति वाक्ये ब्रीहि शब्दे जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रेण जातौ एकवचनम् अस्ति इति वक्तव्यम्। तत्र एकत्वस्य कुत्र अन्वयः इष्यते ब्रीहित्वजातौ, एकत्वस्य अन्वयः ब्रीहित्वजातौ इष्यते, तन्न सम्भवति, यतो हि ब्रीहि शब्दस्य अर्थः ब्रीहित्वविशिष्टब्रीहि, तैक तस्य एकदेशः वर्तते ब्रीहित्वं, तत्र एकत्वस्य अन्वयः न सम्भवति। पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमात्। तत्र नैयायिकाः वदन्ति संपन्नो ब्रीहिति वाक्यम् अस्मदीयं नास्ति, अपि तु इदं वाक्यं वैदिकं वर्तते, अतः अत्र एकदेशे अन्वयः प्रामाणिकः, तस्मात् अत्र पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमः न प्रवर्तते। तर्हि तैरपि सङ्कोचः कृतः, यद्यत् पदार्थपदार्थतावच्छेदकयोः अन्वयबोधः प्रामाणिकः, तत्तदतिरिक्तस्थले पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमः प्रवर्तते। अत्र ब्रीहित्वे स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्त्वसम्बन्धेन एकत्वस्य अन्वयः ब्रीहित्वे एकत्वस्य अन्वयः प्रामाणिकः, ब्रीहित्वे पदार्थैकदेशे एकत्वस्य अन्वयः प्रामाणिकः, अतः अत्र एतद् स्थलं विहाय पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमस्य प्रवृत्तिर्भविष्यति। तद्वत् देवदत्तस्य गुरुकुलम् इत्यत्रापि एकदेशे गुरुत्वे देवदत्तस्य पदार्थस्य अन्वयबोधः प्रामाणिकः, अतः अत्र पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमस्य प्रवृत्तिर्न भविष्यति। तत्र भवतां प्रश्नः यत् तदेव देवदत्तस्य गुरुकुलं सम्पन्नो ब्रीहिति वाक्यं वैदिकमासीत्, अतः एकत्वस्य ब्रीहित्वे अन्वयबोधः कर्तव्यः, प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्तिः, प्रत्ययार्थस्य प्रकृत्यर्थे अन्वयः वक्तव्यः, तत्र व्यक्तिषु एकत्वस्य अन्वयः न सम्भवति, अतः जातौ ब्रीहित्वजातौ एकत्वान्वयः कर्तव्यः। एवञ्च अत्र पदार्थैकदेशे एकत्वस्य अन्वयः प्रामाणिकः अस्य वाक्यस्य वैदिकत्वात्, किन्तु देवदत्तस्य गुरुकुलम् इदं वाक्यं वैदिकं नास्ति, तर्हि अत्र कथम् एकदेशे पदार्थान्वयस्य प्रामाणिकत्वं कथमस्ति इति चेत् उच्यते यत् इदं वाक्यं वैदिकं नास्ति, तथापि अयः शूल दण्डाजिनाभ्याम् इति सूत्रभाष्ये भगवता भाष्यकृता शिवभागवत इति प्रयोगः कृतः, शिवभागवत अत्र भगवान् भक्तिः अस्य इति भागवतः भगवत् शब्दात् अण, शिवस्य भागवतः इति शिवभागवतः, अर्थात् अत्र तद्धित प्रत्ययः अथ च षष्ठी समासः युगपदेव स्वीक्रियते, युगपदेव तद्धिताण प्रत्ययः अथ च षष्ठी समासः युगपदेव शिवभागवत शब्दे स्वीक्रियते, तत्र भागवत शब्दात् भगवत् शब्दात् अणप्रत्ययः शिव, एवञ्च शिवश्च असौ भगवान् तस्य भक्तः, अर्थात् शिवाभिन्न भगवत् भक्तः इत्यर्थे शिवभागवतः इति प्रयोगः भाष्यकारैः कृतः। अत्र शिव इति पदार्थः वर्तते, भागवत्पदार्थः भक्तः, तस्य एकदेशः वर्तते भगवत्, भागवत शब्दस्य अर्थः भगवान् भक्तिः, भक्ति इत्यस्य अर्थः सेव्यः, भज्यते सेव्यते या सा भक्तिः, बाहुल्कात् कर्मणि
तिन प्रत्ययः एवञ्च भक्ति शब्दस्य अर्थः सेव्यः तस्मात् भगवान् सेव्यः अस्य इत्युक्ते भगवान् कस्य सेव्यः भवति भक्तस्य तस्मात् भागवत शब्दस्य अर्थः भक्तः तस्य एकदेशः वर्तते भगवत् शब्दः तस्मिन्नेव भगवत्पदार्थे शिवपदार्थस्य अभेदसम्बन्धेन अन्वयो वर्तते एवञ्च शिवभागवत इत्यस्य अर्थः शिव अभिन्न भगवत् इत्युक्ते शिवाभिन्नः यः भगवान् स सेव्यः य अस्य इत्युक्ते शिवस्य भक्तः शिव अभिन्न यः भगवान् तस्य भक्तः इत्युक्ते शिवभक्तः तर्हि अत्र भाष्यप्रयोगे अयः शूल इति सूत्र भाष्यप्रयोगे भगवता भाष्यकृता भगवत्पदार्थे एकदेशे शिवपदार्थस्य अन्वयः अङ्गीकृतः अतः एकत्र अङ्गीकृतश्चेत् तद्रीत्या देवदत्तस्य गुरुकुलम् इत्यत्रापि एकदेशान्वयः अङ्गीकर्तुं शक्यते तर्हि तत्र उच्यते तत्रैव एकदेशान्वयः स्वीक्रियताम् शिवभागवत इत्यत्रैव भगवता भाष्यकृता एकदेशान्वयः अङ्गीकृतः देवदत्तस्य गुरुकुलम् इति वाक्यं तु भगवता भाष्यकृता न प्रयुक्तम् अतः अत्र एकदेशान्वयः नाङ्गीकार्यः यतोहि भाष्यकारैः किमुच्यते नासूया कर्तव्या यत्रानुगमः क्रियते नासूया कर्तव्या यत्र अनुगमः क्रियते असूयानां गुणेषु दोषाविष्करणम् असूया मया अर्थप्रतिपादनाय यदि किञ्चित् क्रियते तर्हि तत् प्रमाणीकृत्य त्वयापि तथा कर्तव्यम् इति न अतः नासूया कर्तव्या यत्रानुगमः क्रियते तर्हि शिवभागवत इति प्रयोगसिद्ध्यर्थं शिवशब्दस्य पदार्थैकदेशे भगवति पदार्थे अन्वयः मया स्वीक्रियते तत् दृष्टान्तीकृत्य देवदत्तस्य गुरुकुलम् इत्यत्र भवद्भिः यदि तथान्वयः स्वीक्रियते चेत् असूया भवति अतः असूया न कर्तव्या अत एव द्वितीया कारिका आगता समुदायेन सम्बन्धो येषां गुरुकुलादिना संस्पृश्यव्यवांस्तत्र ते तु युज्यन्ते तदवता सह यदि अत्र कः अभिप्रायः प्रथमकारिकया समाधानं जातम् पूर्वस्यां टीकायां देवदत्तस्य गुरुकुलम् इत्यत्र द्वौ मार्गौ प्रदर्शितौ एकः सम्बन्धिशब्दः सापेक्षः नित्यं सर्वः समस्यते वाक्यवत्सा व्यपेक्षा हि वृत्तावपि न हीयते एवञ्च नित्यसाकाङ्क्षस्थले एकदेशान्वयो भवति तर्हि देवदत्तस्य गुरुकुलम् इत्यत्र समाधानं जातम् तर्हि पुनः द्वितीया कारिका आगता समुदायेन सम्बन्धो येषां गुरुकुलादिना संस्पृश्य व्यवास्तत्र ते तु युज्यन्ते तद्वता सह तर्हि अत्र द्वौ मार्गौ किमर्थं प्रदर्शितौ शास्त्रकारैः वस्तुतः इयं कारिका महावैयाकरणस्य भगवतः भर्तृहरेः वर्तते अस्मदीया अतः अस्माकं कृते भगवान् भर्तृहरिः प्रमाणभूतः अतः भर्तृहरि वदति यत् समुदायेन सम्बन्धो येषां गुरुकुलादिना संस्पृश्य व्यवास्तत्ते तु युज्यन्ते तद्वता सह तत्र स्वाभाविकोऽयं प्रश्नः यदि प्रथमया कारिकया समाधानं जातं चेत् तदव्यवहितोत्तरक्षणे एव द्वितीयं समाधानं वदति द्वितीयया कारिकया तत्र किं प्रथमकारिकया यत् समाधानं प्रदत्तं तत्र काचित् अरुचिः आसीत् इति प्रतीयते एव यतोहि एकस्य दोषस्य वारणाय यत्र शास्त्रे उपायद्वयं स्वीक्रियते तत्र प्रायः प्रथमोपाये अरुचिः भवति अत्र
तत्रापि देवदत्तस्य गुरुकुलम् इति वाक्यस्य प्रामाण्य साधनाय कारिकाद्वयेन उपायद्वयं भर्तृहरिणा बोधितम्। तत्र प्रथम कारिकया यह मार्गः प्रदर्शितः तत्र काचित् अरुचिः वर्तते। कारुचि इत्युक्ते अत्र एकदेशान्वयः भवति, एकदेशान्वयं स्वीकृत्य अस्य प्रामाण्यम् आपाद्यते, किन्तु पदार्थः पदार्थेनान्वेति इति नियमस्तु वर्तते एव। अतः अस्मिन् नियमे भवद्भिः सङ्कोचः कर्तव्यः। सङ्कोचः सङ्कोचप्रकारस्तु वर्तते यद्यत् पदार्थपदार्थतावच्छेदकयोः अन्वयबोधः प्रामाणिकः, तत्तदतिरिक्तस्थले पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन अस्य नियमस्य प्रवृत्तिः। अधुरा अत्रैव एकदेशान्वयः कर्तव्यः वर्तते, अस्यैव प्रामाणिकत्वं कथं प्रतिपाद्यते? सम्पन्नो व्रीहि इत्यस्य वैदिकवाक्यत्वेन प्रामाण्यं वर्तते, अतः तस्य साधुत्वम् उपपादनीयम्। किन्तु देवदत्तस्य गुरुकुलं कस्यचित् वेदस्य मन्त्रभागोऽयं किं नास्ति? तर्हि अत्र एकदेशान्वयः प्रामाणिकः नास्त्येव, अतः अत्र एकदेशान्वये पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन इति नियमविरोधः अस्त्येव। परन्तु वैदिकं नास्ति तद्वाक्यं। भाष्यकारम् अधुना सम्पन्नो व्रीहि देवदत्तस्य गुरुकुलं शिवभागवतः इति त्रयः प्रयोगाः सन्ति। अधुना पश्यन्तु, देवदत्तस्य गुरुकुलम् अथ च सम्पन्नो व्रीहि इत्यनयोः वाक्ययोः कः भेदः? सम्पन्नो व्रीहि इति वाक्यं वैदिकं वर्तते, सम्पन्नो व्रीहि इति वाक्यं वैदिकं वर्तते, देवदत्तस्य गुरुकुलम् इति वाक्यं लौकिकमस्ति। तर्हि तत्रापि यत्र वैदिकं वाक्यं वर्तते तत्र तु अन्वयबोधः प्रामाणिकः अस्ति न वा? अस्ति। किन्तु लौकिकवाक्ये पदार्थैकदेशान्वयाङ्गीकारे प्रामाण्यं न भवति, अतः भगवतः भाष्यकारस्य एव आशयं वदति भगवान् भर्तृहरिः। भगवता भाष्यकृता देवदत्तस्य गुरुकुलम् इति वाक्यं प्रयुक्तं, सत्यमेतत्। परन्तु अत्र अन्वयः कथं कार्यः यदि भाष्यकारनयेऽपि एकदेशान्वयः भवति चेत् पदार्थः पदार्थेनान्वेति न तु पदार्थैकदेशेन, अस्य नियमस्य विरोधस्तु अस्त्येव। यदि विरोधं विनापि अत्र अन्वयः स्यात् तर्हि विरोधः न सोढव्यः। विरोधः कुत्र सह्यते? यत्र गत्यन्तरं नास्ति तत्र विरोधः सह्यते, यत्र गत्यन्तरम् अस्ति तत्र विरोधः न सोढव्यः। अत्र गत्यन्तरं वर्तते, तत् किं? तर्हि भर्तृहरिः वदति यत् समुदायेन सम्बन्धो येषां गुरुकुलादिना संस्पृश्याव्यवांस्ते तु युज्यन्ते तद्वता सह। वस्तुतः देवदत्तस्य गुरुकुलम् इत्यादौ देवदत्तपदार्थस्य गुरुपदार्थे गुरुपदार्थैकदेशे अन्वयः नास्ति, अपि तु साक्षात् कुले एव अन्वयः वर्तते। एवञ्च कुलपदार्थे अधुना विशेषणद्वयं, गुरुपदार्थः अथ च देवदत्तपदार्थः। गुरुपदार्थः स्वोत्पाद्यत्वसम्बन्धेन विशेषणं, देवदत्तपदार्थस्तु स्वसम्बन्धिगुरूत्पाद्यत्वसम्बन्धेन विशेषणम्। अतः अत्र गुरुपदार्थरूपम् अवयवं संस्पृश्य देवदत्तपदार्थः गुरुवता कुलेन साकम् अन्वेति, अतः अत्र पदार्थैकदेशान्वयस्य प्रसङ्गः नास्ति। अवगतम्? अतः द्वितीया कारिका, अत एव अन्ते द्वितीया कारिका उपात्ता, यतोहि प्रथमकारिकायां किञ्चित् अस्वारस्यमासीत्, अतः द्वितीया कारिका भर्तृहरिणा उपात्ता।
गुरुकुलम इत्यस्य गुरुत्पाद्यम कुलम इत्यर्थः। न न न अधुना पदा पदार्थ इत्युक्ते कः पदजन्य प्रतीति विशेष्यत्वं पदार्थत्वं पदजन्य प्रतीति विशेष्यत्वं पदार्थत्वं पदजन्या या प्रतीति तस्यां प्रतीत प्रतीति इत्युक्ते ज्ञानं पदजन्या या प्रतीति तस्यां प्रतीतौ कश्चन पदार्थः प्रकार विशेषण विधया भासते कश्चन पदार्थः विशेष्य विधया भासते यः विशेष्य विधया भासते स पदार्थः यः विशेषण विधया भासते स पदार्थैकदेशः। अधुना गुरुकुलम् इत्यत्र इत्यस्य यदि विवरणनं क्रियते तर्हि विशेषणं किमस्ति गुरु विशेष्यं किमस्ति कुलं तर्हि पदजन्य प्रतीति विशेष्यत्वं पदजन्या प्रतीति गुरुनिष्ठ प्रकारता निरूपित कुलनिष्ठ विशेष्यता साली प्रतीति पदजन्या प्रतीति इत्युक्ते गुरुनिष्ठ प्रकारता निरूपित कुलनिष्ठ विशेष्यता साली प्रतीति तादृश प्रतीति विशेष्यत्वं कुत्र अस्ति कुले वर्तते अतः कुल पदार्थः वर्तते पदार्थैकदेशः नास्ति। अतः अधुना देवदत्त पदार्थस्य साक्षात् पदार्थे इत्युक्ते कुले स्वसंबंधि गुरुत्पाद्यत्व संबंधेन अन्वयः अस्ति तस्मात् अत्र एकदेशान्वयस्य प्रसक्तिरेव नास्ति तदुक्तम्। अतएव राजपुरुषैकदेशे राज्ञी ऋद्धस्य इत्यादि विशेषणान्वयो न देवदत्तस्य गुरुकुलम् इत्यादौ तु गमकत्वात् भवत्येव वृत्तिः गमकत्वात् इत्युक्ते शिवभागवत इति भाष्यप्रामाण्यात् अत्र गमकत्वन्नाम सूचकम् अत्र एक यत् नित्यसाकाङ्क्षस्थले वृत्तिः भवत्येव इत्यत्र सूचकं वर्तते शिवभागवत इति भगवतः भाष्यकारस्य प्रयोगः। अतः देवदत्तस्य गुरुकुलम् इत्यादौ गमकत्वात् सूचकत्वात् वृत्तिः भवत्येव। एवम् इत्युक्ते एकार्थीभावरूपसामर्थ्यस्वीकारे राजपुरुष इत्यादौ विशेषणपदे संख्यान्वयोपि एकार्थी भाव कृत एव। कथम राजपुरुषः इति वाक्ये राजपदार्थे संख्या विशेषायाः प्रतीतिर् न भवति। राजपुरुष इति शब्देन राजसंबंधि पुरुष अस्य अर्थस्य एव बोधः भवति। एकत्व विशिष्टः यः राजा तत्संबंधी पुरुषः इति अर्थस्य बोधः न भवति। एवमेव द्वित्व विशिष्टः यः राजा तत्संबंधी पुरुषः इति बोधः न भवति। इत्युक्ते विशेषणे राजपदार्थे संख्यादेः आदिपदेन मृगशीरम् इत्यादौ लिङ्गं ग्राह्यम् अतः संख्यादेहे इत्युक्ते संख्यायाः लिङ्गस्य च विशेषणे अन्वयो न भवति। कथं तत्र एकार्थी भावरूप सामर्थ्य स्वीकारादेव। यदि एकार्थी भावरूप सामर्थ्यं न स्वीक्रियते तर्हि व्यपेक्षारूपं सामर्थ्यं वाक्ये अस्ति राज्ञः पुरुषः तत्र राजपदार्थे एकत्वस्य संख्यायाः अन्वयः भवत्येव। राजपुरुष इत्यत्रापि यदि एकार्थी भावरूप सामर्थ्यं न स्यात् व्यपेक्षारूपमेव सामर्थ्यं स्यात् तर्हि अत्रापि विशेषणे राजपदार्थे एकत्वादि संख्यायाः अथ च मृगक्षीरम् इत्यादौ लिङ्गादेः अन्वयः स्यात् किन्तु न भवति। तत्र किं कारणं यतोहि अत्र संख्यान्वयाभावः एकार्थीभाव कृत एव वर्तते। यदि अत्र व्यपेक्षारूपं सामर्थ्यं स्यात् तर्हि अत्र संख्यादेः अन्वयः स्यात् किं
किमर्थम तरी उच्यते संख्यान्वयं प्रति लिंगान्वयं प्रति च पदेन पृथक उपस्थितिः कारणम् इति कार्यकारण भावः वर्तते संख्यान्वयं प्रति लिंगाद्यन्वयं प्रति पदेन पृथक उपस्थितिः कारणम् व्यपेक्षायां सामर्थ्ये तु राजपदेन राजपदार्थस्य पृथक उपस्थितिः पुरुषपदेन पुरुषपदार्थस्य पृथक उपस्थितिः एवञ्च व्यपेक्षा रूपे सामर्थ्ये स्वीक्रियमाणे राजपदेन राजपदार्थस्य पृथक उपस्थितिः वर्तते इति कृत्वा कारणमस्ति अतः विशेषणान्वय रूपकार्यमपि स्यात् इत्युक्ते संख्यान्वय रूपकार्यमपि स्यात् अतः व्यपेक्षावादिनां नैयायिकानां मते अत्र संख्याद्यन्वयः प्राप्तः किन्तु वैयाकरणमते तु संख्याद्यन्वयः नैव भवति अतः एवं राजपुरुष इत्यादौ विशेषणपदे संख्यान्वयो संख्यानवगमोऽपि एकार्थी भाव कृत एव संख्याविशेषप्रकारेण तत्तदर्थभाने पृथगुपस्थितेस्तन्त्रत्वात् संख्याविशेषस्य प्रतीतिः कुत्र भवति यत्र पृथगुपस्थितिः वर्तते एकार्थीभावरूपसामर्थ्यस्वीकारे तु राजपदेन राजपदार्थस्य पृथक् उपस्थितिः अस्ति नास्ति अपि तु अवयवशक्तिसहकृत समुदायशक्त्या एव अर्थोपस्थितिः वर्तते अवयवशक्तिसहकृत समुदायशक्त्या राजपद राजपुरुषशब्देन उपस्थितिः भवति न तु राजपदेन स्वातन्त्र्येण उपस्थितिः न भवति अतः अत्र पृथक् उपस्थितेः का पृथगुपस्थिते रभावेन अत्र संख्यायाः अन्वयः संख्याविशेषस्य प्रतीतिर्वा न भवति इति एकार्थीभावकृतः अयं विशेषः अतः नागेशभट्टः भगवता भाष्यकारेण यदुक्तं यत् योऽसौ एकार्थीभावकृतः विशेषः स्वत्र वक्तव्यः तर्हि अधुना नागेशभट्टः तदेव वदति यत् एतत् सर्वम् इत्युक्ते विशेषणे ऋद्धस्य अन्वयो न भवति राजपुरुष इत्यादौ संख्याविशेषस्य अवगमो न भवति अथ च संख्यादेः अन्वयो न भवति एतत् सर्वमपि एकार्थीभावकृतविशेषरूपमेव अतः एकार्थीभावरूपसामर्थ्यस्वीकारात् एत् अत्र राजपुरुष इत्यादौ संख्याविशेषस्य प्रतीतिः न भवति विवेक्षारूपसामर्थ्यस्वीकारे तु संख्याविशेषस्य प्रतीतिः स्यादेव यथा घटा इत्यादितो बहुत्वेन त्रिचतुरादि व्यक्तीनां भानं न तु त्रित्वचतुष्टयादिना यथा घटाः इत्युक्ते अत्र घटशब्दात् बहुवचनसंज्ञक जस् प्रत्ययः वर्तते अधुना अयं जस् प्रत्ययः बहुत्वं बोधयति इत्युक्ते द्वित्वादि भिन्नं अर्थं बोधयति तर्हि केन रूपेण बोधयति त्रित्वेन रूपेण चतुष्टयत्वेन रूपेण पञ्चत्वेन रूपेण न बहुत्वं बोधयति अपि तु बहुत्वेन रूपेण एव बहुत्वं बोधयति यतोहि अत्र जस् प्रत्ययस्य बहुवचनसंज्ञा वर्तते बहुत्वम् उच्यते द्वेकयोर्द्विवचननैकवचनीति सूत्रे अथ च बहुषु बहुवचनमिति सूत्रे बहुशब्दस्य अर्थः बहुत्वं द्वेकयोर्द्विवचननैकवचने इति सूत्रे द्विशब्दस्य अर्थः द्वित्वम् एकशब्दस्य अर्थः एकत्वम् अत एव वृत्तौ द्वित्वैकत्वयोर् द्विशब्दस्य अर्थः द्वित्वम् एकशब्दस्य अर्थः एकत्वम् अतः बहुवचन इति संज्ञा अनवर्थसंज्ञा वर्तते बहुत्वम् उच्यते अनेन तद् बहुवचनम् इत्युक्ते जस् प्रत्ययेन त्रित्वाद्यवच्छिन्नस्य बोधः भवति परन्तु न त्रित्वादिना चतुष्टय चतुष्टयत्वादिना अपि तु
बहुत्वेन रूपेण बोधः भवति तदुच्यते यथा घटा इत्यादि तो बहुत्वेनैव त्रिचतुरादि व्यक्तिनां भानं नतु त्रित्व चतुष्टयादिना तथा वृत्तौ राजत्वादिना राजत्वादिना एकानेक व्यक्तिभानं नतु तत्तद्रूपेण यथा द्वयोः राज्ञोः पुरुषः अस्ति तदा तत्र राजत्वेन रूपेणैव पुरुषस्य भानं भवति नतु द्वित्व विशिष्ट राजत्वेन रूपेण पुरुषस्य भानं न भवति राजत्वेन रूपेणैव पुरुषस्य भानं नतु द्वित्वेन रूपेण त्रित्वेन रूपेण पुरुषस्य भानं न भवति अत एव वैयाकरणैः वृत्तौ अभेदैकत्व संख्यायाः प्रतीतिः अंगीक्रियते तदर्थं मंजूषा ग्रंथे भूषण ग्रंथे च अभेदैकत्व संख्या निर्णयः इति स्वतंत्रतया प्रकरणमेव अस्ति अभेदैकत्व संख्या निर्णयः इति प्रकरणमेव वर्तते अतः वृत्तौ कीदृशी संख्या भासते अभेदैकत्व संख्या भासते वृत्तौ अभेदैकत्व संख्या भासते संख्या विशेषस्य प्रतीतिः न भवति यदि तात्पर्यं क्वचित् स्यात् यदि वक्तुः तात्पर्यं भवति तदा द्वित्वसंख्यायाः बहुत्वसंख्यायाश्च प्रतीतिर्भवति किन्तु तदपि न द्वित्वत्वेन रूपेण बहुत्वेन रूपेण वा संख्या सामान्यरूपेण द्वित्वसंख्यायाः बहुत्वसंख्यायाश्च प्रतीतिर्भवति संख्याविशेषरूपेण प्रतीतिर्न भवति वृत्तौ इत्युक्ते वृत्तौ सदा अभेदैकत्व संख्यायाः प्रतीतिर्भवति इति वैयाकरणानां सिद्धान्तः तथा च यथा घटा इत्यादि तो एकानेक व्यक्तिभानं तात्पर्य यथा घटा इत्यादि तो बहुत्वेनैव त्रिचतुरत्वादि व्यक्तिनां भानं न तु त्रित्व चतुष्टयत्वादिना तथा वृत्तौ राजत्वादिनानेक एकानेक व्यक्तिभानं तात्पर्यवशात् न तु एकत्व द्वित्वादिना एवमेव तवाकीनः योष्माकीनः इत्यादौ तद्धितवृत्ति वर्तते तवाकीनः योष्माकीनः इत्यत्र तद्धितवृत्ति वर्तते अत्र युष्मत् शब्दस्य अर्थः सम्बोध्यत्वं युष्मत् शब्दस्य अर्थः सम्बोध्यत्वं यत्र संबोधनस्य पदस्य प्रयोगः क्रियते तत्र सर्वत्रापि तत्सामानाधिकरण्येन युष्मत् शब्दस्य प्रयोगः अथ च क्रिया मध्यमपुरुषैकवचनस्य वा मध्यमपुरुषद्विवचनस्य बहुवचनस्य वा क्रियावाचकं पदं प्रयुज्यते भवान् अयि भो राम आगच्छतु इति वाक्यम् अशुद्धमेव अयि भो राम आगच्छतु इति वाक्यम् अशुद्धमस्ति अयि भो राम आगच्छ यतो हि संबोधन विभक्तिः कुत्र भवति यत्र संबोध्यतावच्छेदक रूपेण यः पदार्थः ज्ञातः तं प्रत्येव संबोधन विभक्तेः प्रयोगः भवति यत्र संबोध्यतावच्छेदक रूपेण ज्ञानमस्ति तत्र नियमेन युष्मत् शब्दस्य एव प्रयोगः यथा संबोध्यतावच्छेदकरूपेण ज्ञानं नास्ति तर्हि संबोधनविभक्तेः प्रयोगोऽपि न भवति तद्यथा राजा भव युद्धस्व एवं प्रयोगः नैव भवति राजा भव युद्धस्व इति प्रयोगः न भो राजन् युद्धस्व इति प्रयोगः अस्ति परन्तु राजा भव युद्धस्व इति प्रयोगः न यतो हि तत्र पुरुषे राजत्वं पूर्वतः न सिद्धम् इत्युक्ते न ज्ञातम् अधुना राजा भव भव इत्यत्र आशिषि लिङ्लोटौ इति सूत्रेण आशीर्वादार्थे लोट् प्रत्ययः वर्तते राजा भव इत्युक्ते भवान् राजा भूयात् इत्यर्थः तर्हि अधुना राजत्वं न सिद्धं वर्तते अतः राजत्वस्य असिद्धत्वात् तस्य सम्बोधनान्ते प्रयोगः न भवति
भोराजन युद्धस्व यः पूर्वतः राजा वर्तते तं प्रति भोराजन युद्धस्व इति वाक्यं प्रयुज्यते किन्तु राजा भव युद्धस्व इति प्रयोगः नैव भवति एवञ्च युष्मत् शब्दस्य अर्थः संबोध्यत्वं युष्मत् शब्दस्य अर्थः संबोध्यत्वं तर्हि अत्र तवाकीनः योस्माकीनः इत्यादौ संबोध्यत्वेनैव एकानेक व्यक्तिभानं न तु एकत्वद्वित्वादिना तवाकीनः इत्यत्र एकत्वविशिष्ट युष्मत् संबंधी अयमर्थः प्रतीयते यौष्माकीनः इत्यत्र बहुत्वविशिष्ट युष्मत् संबंधी अयमर्थः प्रतीयते तर्हि तत्र बहुत्वस्य एकस्याः व्यक्तेः बहूनां व्यक्तिनां वा भानं केन रूपेण एकत्वेन रूपेण एकस्याः व्यक्तेः भानं बहुत्वेन रूपेण बहूनां व्यक्तिनां वा भानं तर्हि उच्यते तत्रापि एकत्वेन रूपेण एकव्यक्तिभानं बहुत्वेन रूपेण बहूनां व्यक्तिनां भानं नास्ति अपितु संबोध्यत्वेन रूपेणैव एकस्याः व्यक्तेः बहूनां व्यक्तिनां च भानं भवति यतो हि अत्रापि वृत्तिः वर्तते वृत्तौ संख्याविशेषस्य प्रतीतिः यत्नं विना न भवति अपितु सर्वत्र अभेदैकत्वसंख्यायाः एव प्रतीतिर्भवति यत्र यत्नः क्रियते यत्नः इत्युक्ते संबोध्यत्वेन रूपेण एकत्वविशिष्ट युष्मत्सम्बन्धी एतादृश अर्थबोधनेच्छया तवाकीनः संबोध्यत्वेन रूपेण बहुत्वविशिष्ट युष्मत्सम्बन्धी एतादृशार्थबोधनया यौष्माकीणः इति प्रयोगः यदा क्रियते तदा एकानेक व्यक्तिभानं भवति परन्तु तत्रापि व्यक्ति संख्यायाः संबोध्यत्वेन रूपेणैव भानं न तु एकत्वेन रूपेण द्वित्वेन रूपेण वा अतः एकार्थीभावरूपे सामर्थ्ये संख्याविशेषस्य अवगमः इत्युक्ते ज्ञानं संख्यात्वेन रूपेण न भवति अपितु तत्तद्रूपेण क्वचित् संबोध्यत्वेन रूपेण राजपुरुष इत्यादौ राजत्वेन रूपेण भवति किन्तु संख्याविशेषरूपेण संख्यायाः भानं न भवति तदुच्यते एवं तवाकीनः यौष्माकीनः इत्यादौ संबोध्यत्वेनैव एकानेक व्यक्तिभानं न तु एकत्वबहुत्वादिना विग्रहवाक्यीय वाक्य एकवचनत्वादिरूपेण शास्त्रप्रवृत्तिमात्रम् इत्युच्यते तर्हि संख्यायाः प्रतीतिर्न भवति तर्हि उच्यते वृत्तौ संख्यायाः प्रतीतिर्नास्ति परन्तु भवद्भिः वैयाकरणैः किम् उच्यते वृत्तिविग्रहयोः समानार्थकत्वनियमः उच्यते खलु वृत्तिविग्रहयोः समानार्थकत्वनियमः अत्र राज्ञः पुरुषः राजपुरुषः इत्युक्ते एकत्वविशिष्टराजसम्बन्धिपुरुषः अयमर्थः गम्यते राजपुरुष इति इत्युक्ते एकत्वस्य प्रतीतिस्तु भवति किन्तु केन रूपेण अधुना प्रतीतिः स्वीक्रियते राजत्वेन रूपेण प्रतीतिः स्वीक्रियते एकस्य राज्ञः राजत्वेन रूपेण प्रतीतिः स्वीक्रियते एकत्वेन रूपेण प्रतीतिः न स्वीक्रियते एवञ्च विग्रहे एकस्य राज्ञः केन रूपेण भानं जातम् एकत्वेन रूपेण वृत्तौ एकस्य राज्ञः केन रूपेण भानं जातम् राजत्वेन रूपेण एवञ्च वृत्तिविग्रहयोः समानार्थकत्वं नास्ति इति प्रश्नः पुनः ब्रवीमि राज्ञः पुरुषः अत्र एकः यः राजा तस्य पुरुषः अयमर्थः प्रतीयते तत्र एकस्य राज्ञः प्रतीति एकत्वेन रूपेण भवति द्वयोः
राज्ञोः पुरुषः इत्युच्यमाने द्वयोः राज्ञोः प्रतीतिः द्वित्वेन रूपेण भवति बहूनां राज्ञां पुरुषः इत्युक्ते त्रित्वसंख्यायाः त्रित्वत्वेन रूपेण प्रतीतिः भवति बहुत्वसंख्यायाः त्रित्वत्वेन रूपेण प्रतीतिः भवति परन्तु वृत्तौ भवद्भिः किम् उच्यते संख्यायाः प्रतीतिः संख्यात्वेन रूपेण न भवति राज्ञः पुरुषः इत्यत्र एकानेक व्यक्तिभानं तु राजत्वेन रूपेण एव भवति तवाकीनः इत्यत्र सम्बोध्यत्वेन रूपेणैव एकानेक व्यक्तिभानं भवति विग्रहवाक्ये एकानेक व्यक्तिभानं संख्यारूपेण जातम् समासे तु वृत्तौ तु एकानेक व्यक्तिभानं राजत्वादिना जातम् इति कृत्वा वृत्तिविग्रहयोः समानार्थकत्वं नास्ति इति प्रश्नः तर्हि उच्यते तत्र संख्या वृत्तौ विग्रहवाक्ये या संख्या भासते एकत्वेन रूपेण या संख्या भासते तस्याः संख्यायाः आरोपः समासादिषु वृत्तिषु क्रियते प्रक्रियावाक्ये या संख्या भासते तस्याः संख्यायाः आरोपः वृत्तौ इत्युक्ते समासादिषु वृत्तिषु क्रियते शास्त्रप्रक्रिया सिद्ध्यर्थम् शास्त्राणां प्रक्रिया यथा स्यात् तदर्थमेव आरोपः क्रियते न तु अस्माकं बोधः यथा स्यात् तदर्थं तत्र आरोपः क्रियते बोधार्थम् आरोपः न क्रियते अपि तु शास्त्रप्रक्रियासिद्ध्यर्थमेव आरोपः क्रियते अधुना विग्रहवाक्ये यद् एकत्वं वर्तते एकत्वेन रूपेण भासमानं यद् एकत्वं तद् वृत्तौ आरोप्यते तर्हि अधुना वृत्तौ अपि एकत्वेन रूपेण एकत्वस्य भानं जातं प्रक्रियावाक्येऽपि एकत्वेन रूपेण एकत्वस्य भानं जातम् इति कृत्वा वृत्तिविग्रहयोः समानार्थकत्वम् आगतं न वा तदुपरि भवतां प्रश्नः स्यात् यदि ये आरोपितम् एकत्वम् अस्ति तर्हि अस्माकं बोधस्य तर्हि उच्यते बोधः न भवति तद् एकत्वं किमर्थम् आरोप्यते शास्त्रप्रक्रियासिद्ध्यर्थमेव आरोप्यते न तु एकत्वं बोधार्थं नारोप्यते अतः विग्रहवाक्य एकवचनादि एकवचनत्वादि आरोपेण शास्त्रप्रवृत्तिमात्रं न तु तद् बोधः इत्युक्ते एकत्वस्य बोधो न भवति अपि तु एकवचनत्वादिकं यद् आरोप्यते तत् शास्त्रप्रक्रियासिद्ध्यर्थमेव आरोप्यते बोधार्थं नारोप्यते तदुक्तं शास्त्रप्रवृत्तिमात्रं न तु तद् बोधः वृत्तिस्वभावविरोधात् इति मञ्जूषायां विस्तरः वृत्तेः स्वभावः वर्तते यत् वृत्तौ संख्याविशेषस्य प्रतीतिः न भवति इति वृत्तेः स्वभावः यदि अधुना आरोपितम् एकवचनत्वादिकं वृत्तौ भासेत तर्हि संख्या वृत्तिस्वभावः विरुध्येत अतः एकवचनत्वादिकं तु विग्रहवाक्यैकवचनत्वादिकं तु आरोप्यते किन्तु प्रक्रियासिद्ध्यर्थम् एव आरोप्यते बोधार्थं नारोप्यते यदि आरोपितम् एकवचनत्वादिकमपि वृत्तिषु भासेत तथा सति वृत्तिस्वभावः विरुध्येत इति मञ्जूषायाम् अभेदैकत्वसङ्ख्यानिर्णये विस्तरः सिद्धान्तलघुमञ्जूषायाम् एकं प्रकरणं वर्तते अभेदैकत्वसङ्ख्या तत्र अयमेव विचारः वर्तते यत् वृत्तौ संख्या भासते न वा भासते इति अयमेव विचारः वर्तते तत्र अस्य विचारस्य विस्तरः इत्युक्ते प्रपञ्चः वर्तते तस्य तत्र अयमेव निर्णयः यत् वृत्तेः स्वभावः वर्तते यत्
तत्र संख्या विशेषस्य प्रतीतिहि न भवति अपितु अभेदैकत्व संख्याया एव प्रतीतिर् भवति। अधुना गमकत्वादेव इत्युक्ते भाष्य प्रामाण्यादेव सूचकत्वादेव शिवस्य भक्त इत्यर्थे शिवस्य भगवतो भक्त इत्यर्थे शिव भागवत इति अयः शूले इति सूत्रे भाष्य प्रयोगः। न न तथा नास्ति। इतः बहुवचनयुक्त समस्त पदस्यापि विग्रहवाक्यावसरे एकवचनेन उक्त्वा अनन्तरं बहुवचनं दर्शयामः, तत्र किं कारणम्? एतदेव कारणं न तत्र किमस्ति, यदि भवतां बहुत्वम् अपेक्षितमस्ति, बहुत्वं यदि अपेक्षितं वर्तते तर्हि बहुवचनान्तेन विग्रहः, यदि बहुत्वं नापेक्षितं तर्हि एकवचनान्तेन विग्रह। किन्तु समासे जाते तु संख्याविशेषस्य बहुत्वस्य एकत्वस्य वा प्रतीतिर् न भवति, अयमेव सिद्धान्तः वर्तते तत्र। किन्तु विग्रहवाक्य प्रदर्शनं कथं भवेत्? एकवचनान्तेनापि भविष्यति, बहुवचनान्तेनापि, यतो हि यस्य शब्दस्य एकवचनमेव नास्ति, यथा अपशब्दः, अपशब्दः नित्यं बहुवचनान्तः, तस्य अधुना एकवचनान्तेन प्रयोगः न क्रियते, बहुवचनान्तेनैव प्रयोगः कर्तव्यः। किन्तु तदापि वृत्तौ अपवृत्ति बहुत्वं न भासते, अपि तु तस्य सामान्यरूपेण एव प्रतीतिः, यथा जलस्य गुणः वर्तते शैत्यं, शैत्यं जलस्य गुणः, एवञ्च अपां शैत्यम् इति समासः। अधुना अत्र अपशब्दस्य षष्ठैकवचने रूपमेव नोपलभ्यते, अतः एकवचनान्तेन अत्र विग्रहः कर्तुं न शक्यते, तथापि अपशैत्यम् इति वाक्ये बहुत्वविशिष्ट अपसम्बन्धिशैत्यम् इत्यर्थस्य प्रतीतिर्न भवति, केवलम् अपसम्बन्धिशैत्यम्, अपवृत्तिशैत्यम् अयमेव अर्थः प्रतीयते। अतः एकवचनान्तेन विग्रहः अस्तु अथवा बहुवचनान्तेन विग्रहः अस्तु, वृत्तौ तु संख्यादिकम् एकत्वादिसंख्यादि एकत्वादिकं संख्या विशेषतया न प्रतीयते इति नियमः। अधुना भवताम् इच्छाधीनं वर्तते यत् कस्य शब्दस्य एकवचनान्तेन विग्रहः, कस्य शब्दस्य बहुवचनान्तेन। यस्य एकवचनं बहुवचनम् एतद् उभयमपि उपलभ्यते, तत्र एकवचनान्तेनैव विग्रहः प्रथमोपस्थितत्वात्। यत्र बहुवचन एकवचनं द्विवचनं नास्ति तत्र बहुवचनान्तेनैव विग्रहः, यस्य च बहुवचनमपि नास्ति एकवचनमपि नास्ति तत्र अगत्या द्विवचनान्तेनैव विग्रहः, यथा उभशब्दः, उभशब्दः नित्यं द्विवचनान्तः, अतः तत्र एकवचनमपि नास्ति बहुवचनमपि नास्ति, तथा सति उभयोः पुरुषयोः इत्युक्ते उभयपुरुषयोः इति द्विवचनान्तेनैव विग्रहः कार्यः, अतः एतत् इच्छाधीनं वर्तते। न एकवचनान्तेनैव, यतोहि अत्र कुमारशब्दस्य एकवचनमपि उपलभ्यते, द्विवचनमपि उपलभ्यते, बहुवचनमपि उपलभ्यते, तर्हि प्रथमोपस्थितत्वात् एकवचनान्तेन विग्रहः, अस्य सम्बन्धः नास्ति, प्रथमोपस्थितत्वात् एकवचनान्तेन विग्रहः। तर्हि द्विवचन भवत्येव भवत्येव, उभशब्दे अपशब्दे तथा दृष्टम्, एवञ्च सत्यं हा एकार्थीभावसामर्थ्यमस्ति न अस्मा। अधुना व्यपेक्षारूपसामर्थ्यस्वीकारे संख्याविशेषस्य प्रतीतिः प्राप्ता, अवगतम्?
एकार्थी भाव रूप सामर्थ्य स्वीकारे तु संख्या विशेषस्य प्रतीतिः न भवति। किं कारणं न भवति? वृत्ति स्वभाव विरोधा। एकार्थी भाव रूप वृत्ति स्वभाव विरोधात् संख्या न प्रतीयते। व्यपेक्षा रूप सामर्थ्यस्य संख्या विरोध स्वभावः नास्ति। यतो हि अधुना उभयवादि सिद्धं वर्तते वाक्ये व्यपेक्षा रूप सामर्थ्यं सिद्धं अस्ति न वा? राज्ञः पुरुषः इति वाक्ये नैयायिकमतेपि व्यपेक्षा रूप सामर्थ्यमस्ति, वैयाकरणमतेपि व्यपेक्षा रूप सामर्थ्यमस्ति। तत्र संख्या विशेषस्य अवगमः भवति न वा? भवति। तेन उभयोः इदं सम्मतं यत् व्यपेक्षा रूप सामर्थ्ये संख्या विशेषस्य अवगमः भवति। अवगतम्? अधुना नैयायिकः समासे व्यपेक्षा रूप सामर्थ्यं स्वीकरोति, तस्मात् संख्या विशेषस्य अवगमः प्राप्तः। वैयाकरणस्तु एकार्थी भाव रूप सामर्थ्यं स्वीकरोति, एतन् मते संख्या विशेषस्य अवगमः न भवति। किं कारणं? वृत्ति स्वभाव विरोधात्। एकार्थी भाव रूप वृत्तेः संख्या विशेष प्रतीतेः संख्या विशेष प्रतीत्यभावः स्वभावः वर्तते। व्यपेक्षा रूप सामर्थ्यस्य स्वभावः न दृष्टः, किन्तु एकार्थी भाव रूप सामर्थ्यस्य स्वभावः वर्तते। अतः अस्माकं नये पूर्वोक्तः संख्या विशेषस्य प्रतीति रूपः दोषः नास्ति, व्यपेक्षावादे तु सदोषः अस्ति। अग्रे चलामः। तर्हि अधुना गमकत्वादेव सूचकत्वादेव अत्र शिवस्य भगवतो भक्त इत्यर्थे शिवभागवत इति अयः शूल इति सूत्रे भाष्ये प्रयोगः। परन्तु तत्र वृत्तिरेव न तु शिवस्य भागवत इति वाक्यं साधु। एतत् यान् अंशः विशेषः यत् शिवस्य भागवतः, अत्र एतादृशस्थलेषु नित्यमेव वृत्तिर्भवति। यथा एतादृशस्थलं वर्तते भाष्ये कृतपूर्वी कटः, कृतपूर्वी कटः अत्र नित्यमेव वृत्तिर्भवति। कृतपूर्वी कटः अत्र नित्यमेव वृत्तिः भवति। तद्वदेव अत्रापि शिवस्य भगवतः भक्तः इत्यर्थे शिवभागवत इति समस्तमेव पदं वक्तव्यं, न तु शिवस्य भागवतः इति वाक्यमपि प्रयोक्तव्यं। तस्मिन् अर्थे तादृशवाक्यं साधु न भवति इति अयम् अंशः अत्र विशेषतया उक्तः। एवञ्च एतादृशस्थले तादृशं वाक्यं न प्रयोक्तव्यं। वाक्यं प्रयुज्यते चेत् तस्मिन् अर्थे तद्वाक्यं साधु न भवति। यथा कृष्णसर्प, कृष्णसर्पशब्दः जातिविशेषस्य बोधकः। यदा कृष्णश्चासौ सर्पश्च इति वाक्यं प्रयुज्यते तदा कृष्णरूपविशिष्टः सर्पः इति अस्य अर्थस्य बोधः स्यात्, जातिविशेषस्य बोधः न सम्भवति। अतः जातिविशेषस्य बोधस्तु समस्तेनैव पदेन सिध्यति। तस्मात् तादृशबोधाय समस्तमेव पदं प्रयोक्तव्यं, न तु वाक्यम्। एवमेव खट्वाक्षेपे इति सूत्रं वर्तते। खट्वाक्षेपे तस्य उदाहरणं खट्वारूढो जाल्मः। तर्हि खट्वारूढः इत्यनेन समस्तेन पदेन निन्दार्थस्य प्रतीतिर्भवति। व्यस्त खट्वां रूढः इति व्यस्तेन तु निन्दार्थस्य प्रतीतिर्नास्ति। अतः निन्दारूप अर्थबोधनाय वाक्यं यदि प्रयुज्यते चेत् तस्मिन् अर्थे तद् वाक्यं साधु न भवति। यदि निन्दारूप अर्थस्य प्रतीतिः कार्या चेत् समस्तं वाक्यमेव प्रयोक्तव्यं, न तु व्यस्तं वाक्यं। यतो हि व्यस्तेन वाक्येन निन्दार्थस्य प्रतीतिः न भवति। तदवत्
यदि व्यस्तं प्रयुज्यते शिवस्य भागवतः तर्हि अस्मिन् अर्थे शिवा भिन्नः यः भगवान् तस्य भक्तः इत्यर्थस्य प्रतीतिः न भविष्यति। अतः अस्मिन् अर्थे शिवस्य भक्तः इत्यस्मिन् अर्थे शिवस्य भागवतः इति वाक्यं न साधु। अधुना अग्रे चलामः। तत्र भगवच्छब्दात् अण प्रत्ययः शिवशब्देन भगवच्छब्दस्य समासश्च युगपदेव भवति इति प्राग् अस्माभिः चिन्तितम्। अतः अत्र भगवत् शब्दात् अण प्रत्ययः शिवशब्देन समासश्च युगपदेव भवति गमकत्वात्। अन्यथा पूर्वं शिवशब्देन समासस्य तदनन्तरम् अण प्रत्ययस्य तथा सति तद्धितेश्वचामादेः इति सूत्रेण शिवघटक इकारस्य स्थाने वृद्धि स्यात्, एवञ्च शैव भगवत इति प्रयोगः स्यात्, न तु शिव भागवतः। अतः अत्र समासवृत्तिः तद्धितवृत्तिश्च युगपदेव अङ्गीकार्या, अतः शिवभागवत इति प्रयोगः सिध्यति। तत्र तथोपस्थितिश्च इत्युक्ते शिव भागवत शब्देन शिव अभिन्न भगव शिव अभिन्नः यः भगवान् तस्य भक्तः इत्यर्थस्य उपस्थितिस्तु अवयव शक्ति सहकृत समुदाय शक्त्या एव भवति। तत्र अवयवः यः वर्तते शिव भगवत इति च तन्निष्ठशक्तिसहकृतसमुदायशक्त्या एव शिवस्य भक्तः इत्यर्थस्य उपस्थितिर्भवति। यतोहि अवयवस्य या शक्ति निश्चिता तस्याः शक्तेः त्यागे किञ्चित् प्रमाणं नास्ति, अतः प्रमाणाभावात् अवयवनिष्ठायाः शक्तेः त्यागो न भवति, अपितु तत्सहकृतसमुदायशक्त्या एव अर्थः बोध्यते। तदुक्तं तथोपस्थितिश्च समुदायशक्तिसाध्या, एवञ्च क्लृप्तशक्तित्यागे मानाभावात् प्रत्येकशक्तिसहकृतया समुदायशक्त्या तथोपस्थितिः, अयमेव एकार्थीभावः। अधुना एकार्थीभावः यत्र अवयवशक्तिसहकृतसमुदायशक्त्या अर्थबोधो भवति, तत्र एकार्थीभावरूपसामर्थ्यं भवति। यत्र अवयवशक्तिसहकृतसमुदायशक्त्या अर्थबोधो भवति तत्र एकार्थीभावरूपसामर्थ्यं भवति इति निश्चित्य अयमेव विशिष्य दर्शयति। अयमेव एकार्थीभावः इत्युक्ते यत्र अवयवशक्तिसहकृतसमुदायशक्त्या अर्थबोधो भवति सोऽयम् एकार्थीभावः। तत्र भवतां प्रश्नः स्यात्, शिवभागवतादिषु शब्देषु अवयवशक्तिः अपि अस्ति समुदायशक्तिरपि अस्ति, एवञ्च अवयवशक्तिसहकृतसमुदायशक्त्या अर्थः बुध्यते खलु, तर्हि वैपरीत्यं कुतो न भवति? समुदायशक्तिसहकृत अवयवशक्त्या अर्थः कथं न बुध्यते? अत्र अवयवशक्तिरपि अस्ति समुदायशक्तिरपि अस्ति, यतोहि क्लृप्तशक्तित्यागे मानाभावात् इत्युक्तम्। अवयवानां शक्तिः क्लृप्ता वर्तते, तस्मात् क्लृप्तायाः शक्तेः निश्चित अवयवानां शक्तिः निश्चिता वर्तते, यतोहि शिव इत्युच्यते यदा स्वतन्त्रतया तत्र शक्तिः अस्ति न वा, अतः अवयवानां शक्तिः क्लृप्ता इत्युक्ते निश्चिता अस्ति, अतः निश्चितायाः शक्तेः त्यागे मानाभावात् अवयवनिष्ठा शक्तिपि अस्ति। अधुना एतावता प्रमाणेन समुदायनिष्ठा शक्तिरपि साधिता, एवञ्च अवयवशक्तिसहकृतया समुदायशक्त्या राजपुरुषादिशब्देभ्यः अर्थबोधो भवति। तत्र भवतां प्रश्नः, यत्
समुदाय शक्ति सहकृत अवयव शक्तिया अर्थबोधा कथन न भवति तथापि अर्थबोधा कदाचित स्यात् तर्हि उच्यते तथा अर्थबोधा प्राप्तः किंतु तथा अर्थबोधा न भवति यतो हि अवयव शक्तिया जायमानार्थबोधं प्रति समुदाय शक्तिया जायमानार्थबोधः प्रतिबंधको भवति योगात् रूढिर् बलीयसि योगात् रूढिः बलीयसि अत्र समुदाय शक्तिया यः अर्थः उपस्थितो भवति स अर्थः अंतरंगः यतो हि समुदाये एका शक्तिः वर्तते अतः तया शक्तिया या उपस्थितिः भवति यः अर्थः उपस्थितो भवति सा उपस्थिति अंतरंगा स अर्थश्च अंतरंगः यतो हि समुदाय शक्तिः यत्र अर्थम् उपस्थापयति तत्र प्रकृत्यार्थः कः प्रत्ययार्थः कः पूर्वपदार्थः कः परपदार्थ उत्तरपदार्थः कः इत्यादिकं नालोचयति अतः अवयव अवयवार्थ अवयवार्थं निरपेक्ष्य अनालोच्य समुदाय समुदाय शक्त्या अर्थस्य उपस्थितिर्भवति समुदाय शक्त्या अतः यम उपस्थितिः अंतरंगा वर्तते यत्र अवयव शक्त्या अर्थोपस्थितिः भवति तत्र कथं स्यात् शिव शब्दस्य कः अर्थः भगवत शब्दस्य कः अर्थः अण प्रत्ययश्च कस्मिन् अर्थे विहितः इति अवयवार्थस्य आलोचना पूर्वकं ज्ञान पूर्वकं अवयव शक्त्या अर्थस्य उपस्थितिर्भवति तर्हि यत्र अवयव शक्त्या अर्थस्य उपस्थितिः तत्र त्रयाणां प्रकृतस्थले त्रयाणां अर्थानां आलोचना कर्तव्या स्यात् शिव पदार्थस्य भगवत पदार्थस्य अण प्रत्ययार्थस्य च इति कृत्वा तत्र विलम्बः भवति अतः अवयव शक्त्या विलम्बेन अर्थोपस्थितिः वर्तते समुदाय शक्त्या यत्र अर्थबोधः तत्र भगवत शब्दस्य कः अर्थः शिव शब्दस्य कः अर्थः अण प्रत्ययार्थस्य कः इति आलोचनस्य आवश्यकता न भवति अतः समुदाय शक्त्या शीघ्रोपस्थितिः वर्तते अवयव शक्त्या विलम्बेन उपस्थितिर्भवति अतः विलम्बेन उपस्थितिः बहिरंगा शीघ्रोपस्थितिः अंतरंगा शीघ्रोपस्थिति निमित्तकत्वेन समुदाय शक्त्या उपस्थितः अर्थः अंतरंगः अवयव शक्त्या विलम्बो विलम्बेन उपस्थिति विषयकत्वात् अवयवार्थः बहिरंगः एवं च असिद्धं बहिरंगं अंतरंगे अंतरंगे क्रियमाणे बहिरंगं असिद्धं भवति तस्मात् अव्यवार्थं प्रति अव्यवार्थ विषयकोपस्थितिं प्रति समुदाय विषयकोपस्थितेः प्रतिबंधकत्वं भवति अतएव प्रामाणिकैः आचार्यैः उच्यते योगात् रूढिर् बलीयसि योगापेक्षया रूढि शक्तिः बलवती भवति रूढि शक्तेः बलीयस्त्वे किं बीजं किं कारणं अंतरंगत्वमेव योगाद् रूढिर् बलीयसि बलवत्वे कः हेतुः बलवत्वे हेतुः अंतरंगत्वमेव यतो हि रूढि शक्त्या यत्र अर्थस्य उपस्थितिः सा उपस्थितिः अंतरंगा भवति यत्र अवयव शक्त्या अर्थस्य उपस्थितिः सा बहिरंगा भवति अतः योगाद् रूढिः बलीयसि इत्युक्त्या समुदाय शक्तिः अधुना बलीयसी वर्तते अतः अव्यवार्थोपस्थितिं बाधते अधुना भवतां प्रश्नः स्यात् यद् अधुना एकार्थी भावः रूढी शक्ति नास्ति खलु रूढी शक्ति तु किम् एकार्थी भावः अधुना रूढी नास्ति रूढी शक्ति तु गंगादिशब्दे वर्तते तर्हि अयम् एकार्थी भावः कथं रूढी तर्हि उच्यते समुदाय शक्ति रूढी शक्तितः नातिरिच्यते
या समुदाय निष्ठा शक्ति वर्तते सा रूढ़ी शक्तिया न भिद्यते, या च रूढ़ी शक्ति वर्तते सा शक्तिया नातिरिच्यते, या रूढ़ी शक्ति वर्तते सा अविधा शक्ते है भिन्ना नास्ति, या रूढ़ी शक्ति वर्तते तस्याः भिन्नः समुदाय शक्ति नास्ति। अतः अधुना अभेदः समागतः ऐक्यं समागतं, तस्मात् अत्र योगाद् रूढिर्बलीयसि इति न्यायेन समुदाय शक्तिः अवयवशक्तिं प्रतिबध्नाति। अतः अवयवशक्तेः सत्त्वेऽपि अवयवार्थस्य बोधो न भवति। जहत् स्वार्था वृत्तिः पदानाम् आनर्थक्यम् इति तु न युक्तम्। तत्र उच्यते यत् समासादिषु वृत्तिषु जहत् स्वार्था अजहत् स्वार्था इति द्वे वृत्ती भवतः। तत्र अजहत् स्वार्था वृत्ति अङ्गीक्रियताम्। अधुना अयमेव प्रश्नः आसीत्, यदि अवयवशक्ति सहकृत समुदाय शक्तिया उपस्थिति स्वीक्रियते तर्हि कथंचित वैपरीत्यम अपि भवितुम अर्हति। समुदाय शक्ति सहकृत अवयवशक्त्यार्थ उपस्थिति स्यात्, तर्हि उच्यते समुदाय शक्ति एव अंगीक्रियताम्, अवयवशक्ति नांगीक्रियताम्। इत्युक्ते जहत् स्वार्था वृत्तिः अंगीक्रियताम्। जहति पदानि स्वार्थं यस्यां वृत्तौ सा जहत् स्वार्था वृत्ति। अतः जहत् स्वार्थायां वृत्तौ प्रत्येकं पदानाम् अनर्थकत्वम् अस्ति। अतः अनर्थकत्वं तथा सति अव्यवार्थस्य प्रतीतेः प्रसक्तिरेव नास्ति, तस्मात् तदर्थं योगाद् रूढिर्वलीयसि इत्यादिकं न वक्तव्यं भवति। तर्हि उच्यते जहत् स्वार्था वृत्तिः पदानाम् अनर्थक्यम् इति तौ न युक्तम्, यतो हि महाबाहुः महान् चासौ बाहुश्च इति महाबाहुः। अत्र आन् महतः समानाधिकरण जातीययोः इति सूत्रेण आत्वं न स्यात्, यतो हि आन् महतः समानाधिकरण जातीययोः इति सूत्रे महच्छब्दः विशिष्टरूपोपादानं महच्छब्दस्य विशिष्टरूपोपादानम् अस्ति। विशिष्टरूपोपादान विषये अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिर्भवति। एवञ्च आन् महतः समानाधिकरण जातीययोः इति सूत्रस्य अर्थः स्यात् यत् अर्थवतः महच्छब्दस्य स्थाने आत्मं स्यात् समानाधिकरणे जातीयर प्रत्यये च परतः। अत्र अधुना समानाधिकरण्यमस्ति, परन्तु जहत्स्वार्थायां वृत्तौ महच्छब्दस्य अर्थवत्त्वं नास्ति, अतः अर्थवत् महच्छब्दस्य अभावात् अत्र आत्वं न स्यात्, तथा च महाबाहु इति प्रयोगः न सिद्ध्येत। एवमेव सुपन्थाः अत्रापि पथिन शब्दस्य स्थाने आत्वं न स्यात्। सुष्ठु पन्था यस्य अथवा सुष्ठु पन्था सुपन्था इति विग्रहे अत्र पूर्वपदं सुपदम् उत्तरपदं पथिन् पदम्, तस्य अधुना जहत्स्वार्थायां वृत्तौ अर्थः नास्ति, एवञ्च अत्र आत्वं न सिद्ध्येत, तस्मात् जहत्स्वार्था वृत्तिः नाङ्गीकार्या। तर्हि उच्यते कुत्र जहत्स्वार्था वृत्ति अङ्गीक्रियते, तर्हि यत्र अव्यवार्थेन साकं समुदायार्थस्य विरोधः अस्ति तत्रैव जहत्स्वार्था वृत्तिः अङ्गीक्रियते। तदुक्तं जहत्स्वार्था तु तत्रैव यत्र रूढी विरोधिनी, यत्र रूढ्यर्थेन इत्युक्ते समुदायार्थेन साकम् अव्यवार्थस्य विरोधः अस्ति तत्र जहत्स्वार्था वृत्तिः अङ्गीकार्या। अग्रे तर्हि अत्र उच्यते भो जहत्स्वार्था वृत्ति अङ्गीक्रियतां महाबाहु इत्यादौ, तत्र सम्प्रतिकाभावेऽपि भूतपूर्वगतिः आश्रियते इति एका परिभाषा अस्ति। अत्र महान् चासौ बाहुश्च इति महाबाहु, अत्र समासवृत्तेः प्राक् महच्छब्दस्य अर्थवत्त्वमस्ति न वा? आसीदेव, समासवृत्तेः प्राक् महच्छब्दस्य अर्थवत्त्वम् आसीत्। अधुना वृत्त्यनन्तरम् अत्र जहत्स्वार्थायाः वृत्तेः सत्वात् अत्र अर्थवत्त्वं नास्ति,
अतः संप्रतिकाभावेपि भूतपूर्व गतिः आश्रियते तस्मात् महच्छब्दस्य भूतपूर्व अर्थवत्त्वमादाय आत्वं भविष्यति अतः जहत्स्वार्थावृत्तिः अंगीक्रियताम् उच्यते तथा अंगीकर्तुं न शक्यते यतो हि संप्रतिकाभावेपि भूतपूर्व गतिः आश्रियते अयं न्यायः कुत्र प्रवर्तते यत्र गत्यंतरं नास्ति यत्र गत्यंतरं नास्ति तत्र अयं न्यायः प्रवर्तते यत्र तु गत्यंतरम् अस्ति तत्र अस्य न्यायस्य प्रवृत्तेः आवश्यकता नास्ति अत्र गत्यंतरं वर्तते जहत् अजहत्स्वार्थावृत्तिः अंगीक्रियताम् तथा सति आत्वं भविष्यति अतः अत्र आत्मसिद्ध्यर्थं संप्रतिकाभावे भूतपूर्व गतिः आश्रियते इति परिभाषा नांगीक्रियते तदुक्तं वृद्धैः जहत्स्वार्थात् तत्रैव यत्र रूढिर् विरोधिनी इति अव्यवार्थ विरुद्धो यत्र समुदायार्थस् तत्रैव सा इत्युक्ते जहत्स्वार्था वृत्तीति तदर्थः यथा गौर खर कृष्ण सर्पादौ अत्र अव्यवार्थ विरुद्धः समुदायार्थः वर्तते रथंतर शब्दः कुशल शब्दः मंडप शब्दः अनेके शब्दाः सन्ति तत्र अव्यवार्थ विरुद्धः समुदायार्थः प्रतीयते अतः तत्र जहत्स्वार्था वृत्तिः अंगीकार्या यत्र तु अव्यवार्थ विरुद्धः समुदायार्थः न प्रतीयते राजपुरुषादौ औपगवादौ तत्र जहत्स्वार्था वृत्ति नांगीकार्या अपितु अजहत्स्वार्था वृत्ति एव अंगीकार्या अधुना समर्था पदविधि इति सूत्रम् किञ्चित् पञ्चक्षण अधुना समर्था पदविधि इति सूत्रम् षड्विधेषु सूत्रेषु कीदृशं सूत्रमस्ति तर्हि नागेशभट्टः वदति परिभाषेयम् इदं सूत्रं परिभाषासूत्रं वर्तते परिभाषायाः लक्षणं प्रथमे व्याख्याने उक्तम् अनियमे नियमकारिणी परिभाषा नियमशब्दस्य व्यवस्थार्थः एवञ्च अव्यवस्थायां व्यवस्थाकारिणी परिभाषा अधुना अव्यवस्था कीदृशी आसीत् तर्हि यत्र सामर्थ्यमस्ति तत्रापि वृत्तिः प्राप्ता यत्र सामर्थ्यं नास्ति तत्रापि वृत्तिः प्राप्ता यतो हि द्वितीयाश्रितात्रितपतितगतात्यस्तप्राप्तापन्नैः इति सूत्रे यदि समर्थपरिभाषा नोपतिष्ठते तर्हि द्वितीयान्तं सुबन्तेन सह समस्यते एतावानेव अर्थः स्यात् तर्हि पश्य कृष्णं श्रितो राममित्रम् इति वाक्यमस्ति अत्र द्वितीयान्तं वर्तते कृष्णमिति श्रितादिशब्दः श्रितादिशब्देष्वन्यतमशब्दः वर्तते श्रिति इति शब्दः अतः अत्र सामर्थ्याभावेपि समासः प्राप्तः कृष्णं श्रितः यत्र सामर्थ्यमस्ति तत्रापि समासः प्राप्तः इति कृत्वा यत्र समासः न इष्टः तत्रापि समासः प्राप्तः यत्र समासः इष्टः तत्रापि समासः प्राप्तः इति कृत्वा अव्यवस्था जाता यत्र समासेन न भाव्यं तत्रापि समासः प्राप्तः तर्हि व्यवस्था अस्ति अव्यवस्था वा अव्यवस्था वर्तते अतः अव्यवस्थायां व्यवस्थाकारिणी वर्तते समर्था पदविधि इति परिभाषा इयं परिभाषा गच्छति चेत् समर्था द्वितीयाश्रितातीत इति सूत्रस्य अर्थः द्वितीयान्तं द्वितीयान्तं समर्थेन सुबन्तेन सह समस्यते अधुना द्वितीयान्तं वर्तते कृष्ण अम् इति सुबन्तं वर्तते श्रितसु इति परन्तु श्रितसु इति सुबन्तं समर्थसुबन्तं नास्ति यतोहि सामर्थ्यन्नां परस्परान्वयित्वम् अत्र श्रितशब्दस्य राममित्रमित्यत्र अन्वयः वर्तते कृष्णशब्दे तु अन्वयः नास्ति कृष्णपदार्थस्य दर्शनक्रियायाम् अन्वयः वर्तते तत्र श्रित्पदार्थे अन्वयः नास्ति इति कृत्वा अत्र सामर्थ्यस्य अभावे समर्थसुवन्तस्य श्रित इत्यस्य अभावात् अत्र द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति सूत्रेण समासो न भवति एवमेव
अन्याशु वृत्तिष्वपि गेयम् यथा सनाद्यंत वृत्तौ पुत्रः आत्मनः इच्छति इति पुत्रीयति अयम् प्रयोगः भवति किन्तु आत्मनः परमं पुत्रं इच्छति आत्मनः परमं पुत्रं इच्छति इति विग्रहे पुत्रीयति इति प्रयोगः नास्ति यतो हि अत्र पूर्वपदं पुत्रपदं परमपदार्थम् आकांक्षते एवञ्च साकांक्षस्थले सामर्थ्यं न भवति अतः अत्र सामर्थ्याभावे सनात्यन्तवृत्तिः न भवति तदेव पठितुम् इच्छति इति पिपठिषति किन्तु शोभनं पठितुम् इच्छति शोभनं पठितुम् इच्छति इत्यर्थे पिपठिषति इति प्रयोगः नैव भवति किं कारणं न भवति तत्र सामर्थ्यं न वर्तते सनाद्यन्तवृत्तिः अस्ति यञ्च वृत्ति सामर्थ्ये सत्येव भवति शोभनं पठितुम् इच्छति इति विग्रहे अत्र सामर्थ्यं नास्ति तस्मात् अत्र वृत्तिः न भवति एवमेव परमः तदा भवति तदा भवति परन्तु परमं पुत्रं व्यस्ते न भवति परमश्चासौ पुत्रस्य इति परमपुत्रः तम् इच्छति इति परमपुत्रीयति इति प्रयोगः भवति परन्तु परमं पुत्रम् इच्छति इति विग्रहे तु नैव भवति एवमेव उपगोरपत्यम् इत्यर्थे औपगवः इति प्रयोगः भवति उपगोरपत्यम् इत्यर्थे औपगवः इति प्रयोगः भवति परन्तु गृहम् उपगोः अपत्यं देवदत्तस्य गृहम् उपगोः अपत्यं देवदत्तस्य इति विग्रहे औपगवः इति प्रयोगः नैव भवति यतोहि अपत्यम् इत्यर्थस्य योगः देवदत्तेन साकं वर्तते उपगोः इति षष्ठ्यन्तेन साकं नास्ति तत्र गृहपदार्थस्य अन्वयः वर्तते इति कृत्वा अत्र सामर्थ्यं नास्ति तस्मात् अत्र तद्धितवृत्ति न भवति एवमेव एकशेषः एकशेषः कुत्र न भवति सामर्थ्यं कुत्र नास्ति यत्र एकशेषः न भवति तर्हि उच्यते इदितो नुम् धातोः तत्र इत् इत् इति अस्ति तत्र स्वरूपाणाम् एकशेष एकविभक्तौ इत् शब्दस्य सर्वस्यां विभक्तौ समानं रूपं द्वितीयस्य इत् शब्दस्यापि सर्वस्यां विभक्तौ समानं रूपमस्ति इति कृत्वा अत्र स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रेण एकशेषः प्राप्तः परन्तु अत्र सामर्थ्यं नास्ति कथं यतोहि इत् इत्युक्ते इकारः इत् संज्ञकः यस्य असौ इदित् अत्र प्रथम इत् पदार्थस्य द्वितीय इत् पदार्थे अन्वयः द्वितीय इत् पदार्थस्य अन्यपदार्थधातुः अन्वयः अत्र परस्परम् अन्वयः नास्ति परस्परम् अन्वयः कदा स्यात् यदा प्रथम इत् पदार्थस्य द्वितीय इत् पदार्थे द्वितीय इत् पदार्थस्य प्रथम इत् पदार्थे अन्वयः स्यात् तदा परस्परम् अन्वयः स्यात् परन्तु तथा नास्ति अतः इदितोनुम् धातोः अत्र इदित् इत्यत्र एकशेषः न प्रवर्तते यतोहि एकशेषः वृत्तिः वृत्तिश्च सामर्थ्यस्य सत्त्वे एव भवति तत्र इदित् इत्यत्र सामर्थ्यं नास्ति तस्मात् एकशेषः न प्रवर्तते इति तस्य उदाहरणम् एवमेव कृद्वृत्तेः शोभनं कुम्भं करोति शोभनं कुम्भं करोति इति कुम्भकारः अयं प्रयोगः नैव भवति तस्मात् पञ्चस्वपि विशेषतः छात्राणां कृते पञ्चस्वपि वृत्तिषु यत्र सामर्थ्यं नास्ति तत्र वृत्तिर्न भवति यत्र सामर्थ्यं वर्तते तत्र वृत्तिर्भवति इति छात्राणां सम्यग् अवबोधनाय कक्षायां भवद्भिः तादृशम् उदाहरणं वक्तव्यम् अधुना कनिष्ठाः तथा बोधनीयाः अन्यथा ज्ञानमेव केवलं समासवृत्तौ उदाहरणं प्रस्तूयते किन्तु सनवृत्तौ क्यच् वृत्तौ काम्यच् एवमेव तद्धित कृत इत्यादिषु कुत्र सामर्थ्यम् अस्ति कदा सामर्थ्यं भवति कदा वा सामर्थ्यं न भवति इति छात्राः शास्त्रिपर्यन्तं ज्ञातुं नैव प्रभवन्ति अतः शास्त्रिकक्षायामेव सिद्धान्तकौमुदी पाठ्यते अतः
तत् सर्वस्याः वृत्तेः उदाहरणं गेयम् अत्र सामर्थ्यं नास्ति तस्मात् वृत्तिर् न भवति अत्र सामर्थ्यम् अस्ति तस्मात् वृत्तिर् भवति इति छात्राणाम् अस्माकं कनिष्ठानां सम्यक् ज्ञानं भवति अतः अस्माभिः दृष्टं यत् पञ्चस्वपि वृत्तिषु यत्र सामर्थ्यमस्ति तत्र वृत्तिर् भवति यत्र सामर्थ्यं नास्ति तत्र वृत्तिर् न भवति एतच्च समर्थसूत्रस्य परिभाषासूत्रत्वेव सङ्गच्छते तस्मात् परिभाषेयम् इतः एतावदुक्त्वा स्वामीचरणान् प्रणम्य अद्यतनस्य व्याख्यानस्य समाप्तिः उद्घोष्यते अर्पणमस्तु।